अथ श्री शनि कवचम्। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णौ पातु यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। अथ श्री राहु कवचम्। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं लोकानां भयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकाशूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यपः गुल्फौ गृहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। अथ श्री केतु कवचम्। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महाशुरः ऊरू पातु महाशीर्षो जानुनी मेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः यैदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। अथ श्री शनि कवचम्। ब्रह्मा उवाच शृणुध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं
कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः। नेत्रे छायात्मजः पातु कर्णौ पातु यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा। ऊरू ममान्तकः पातु यमो जानुयुगं तथा। पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। अथ श्री राहु कवचम्। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं लोकानां भयप्रदं। नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः। चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान्। नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम। जिह्वां मे सिंहिकासूनुः कण्ठं मे कठिनाङ्घ्रिकः। भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ। पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः। कटिं मे विकटः पातु ऊरू मे सुरपूजितः। स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यपः। गुल्फौ गृहपतिः पातु पादौ मे भीषणाकृतिः। सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। अथ श्री केतु कवचम्। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं। ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः। पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः। घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः। पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः। हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः। सिंहासनः कटिं पातु मध्यं पातु महाशुरः। ऊरू पातु महाशीर्षो जानुनी मेति कोपनः। पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः। यैदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। अथ श्री शनि कवचम्। ब्रह्मा उवाच शृणोध्वमृषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरेरिदमनुत्तमं। कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः।
नेत्रे छायात्मजः पातु कर्णौ पातु यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। अथ श्री राहु कवचम्। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं लोकानां भयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकाशूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यपः गुल्फौ गृहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। अथ श्री केतु कवचम्। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महाशुरः ऊरू पातु महाशीर्षो जानुनी मेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः यैदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। अथ श्री शनि कवचम्। ब्रह्मा उवाच शृणोध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णौ पातु यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः
स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। अथ श्री राहु कवचम्। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं लोकानां भयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकाशूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यपः गुल्फौ गृहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। अथ श्री केतु कवचम्। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महाशुरः ऊरू पातु महाशीर्षो जानुनी मेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः यैदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। अथ श्री शनि कवचम्। ब्रह्मा उवाच शृणोध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णौ पातु यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा
ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः अथ श्री राहु कवचं प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं लोकानां भयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकाशूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यपः गुल्फौ गृहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः अथ श्री केतु कवचं केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महाशुरः ऊरू पातु महाशीर्षो जानुनी मेतिकोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः यैदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत् अथ श्री शनि कवचं ब्रह्मा उवाच शृणोध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णौ पातु यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः
इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। अथ श्री राहु कवचम्। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं लोकानां भयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकाशूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यपः गुल्फौ गृहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। अथ श्री केतु कवचम्। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महाशुरः ऊरू पातु महाशीर्षो जानुनी मेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः यैदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। अथ श्री शनि कवचम्। ब्रह्मा उवाच शृणोध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णौ पातु यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा
कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। अथ श्री राहु कवचम्। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं लोकानां भयप्रदं। नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकाशूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यपः गुल्फौ गृहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। अथ श्री केतु कवचम्। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महाशुरः ऊरू पातु महाशीर्षो जानुनी मेतिकोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः यैदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। अथ श्री शनि कवचम्। ब्रह्मा उवाच शृणोध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णौ पातु यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः। अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित्।
इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा 12ष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। अथ श्री राहु कवचम्। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं लोकानां भयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकाशूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यपः गुल्फौ गृहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। अथ श्री केतु कवचम्। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महाशुरः ऊरू पातु महाशीर्षो जानुनी मेतिकोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः यैदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। अथ श्री शनि कवचम्। ब्रह्मा उवाच शृणोध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णौ पातु यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा 12ष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः।
अथ श्री राहु कवचम् प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं लोकानां भयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकाशूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे शूरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यपः गुल्फौ गृहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। अथ श्री केतु कवचम् केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महाशुरः ऊरू पातु महाशीर्षो जानुनी मेतिकोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः यैदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। अथ श्री शनि कवचम् ब्रह्मा उवाच शृणोध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णौ पातु यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। अथ श्री राहु कवचम् प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं लोकानां भयप्रदं नीलाम्बरः शिरः पातु
ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकाशूनुः कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे सुरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यपः गुल्फौ गृहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। अथ श्री केतु कवचम्। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महाशुरः ऊरू पातु महाशीर्षो जानुनी मेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः यैदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्। अथ श्री शनि कवचम्। ब्रह्मा उवाच शृणोध्वमृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु भालं मे सूर्यनन्दनः नेत्रे छायात्मजः पातु कर्णौ पातु यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं ग्रहपतिः पातु मन्दः पातु कटिं तथा ऊरू ममान्तकः पातु यमो जानुयुगं तथा पादौ मन्दगतिः पातु सर्वाङ्गं पातु पिप्पलः अङ्गोपाङ्गानि सर्वाणि रक्षेन्मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठेत् सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्थो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनिः अष्टमस्थे सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं शौरेर्यन्निर्मितं पुरा द्वादशाष्टमजन्मस्थ दोषान्नाशयते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाशयते प्रभुः। अथ श्री राहु कवचम्। प्रणमामि सदा राहुं शूर्पाकारं किरीटिनं सैंहिकेयं करालास्यं लोकानां भयप्रदं नीलाम्बरः शिरः पातु ललाटं लोकवन्दितः चक्षुषी पातु मे राहुः श्रोत्रे त्वर्धशरीरवान् नासिकां मे धूम्रवर्णः शूलपाणिर्मुखं मम जिह्वां मे सिंहिकाशूनुः
कण्ठं मे कठिनाङ्घ्रिकः भुजङ्गेशो भुजौ पातु नीलमाल्याम्बरः करौ पातु वक्षस्थलं मन्त्री पातु कुक्षिं विधुन्तुदः कटिं मे विकटः पातु ऊरू मे शूरपूजितः स्वरभानुर्जानुनी पातु जङ्घे मे पातु जाड्यपः गुल्फौ गृहपतिः पातु पादौ मे भीषणाकृतिः सर्वाण्यङ्गानि मे पातु नीलचन्दनभूषणः। अथ श्रीकेतुकवचम्। केतुं करालवदनं चित्रवर्णं किरीटिनं प्रणमामि सदा केतुं ध्वजाकारं ग्रहेश्वरं चित्रवर्णः शिरः पातु भालं धूम्रसमद्युतिः पातु नेत्रे पिङ्गलाक्षः श्रुति मे रक्तलोचनः घ्राणं पातु सुवर्णाभश्चिबुकं सिंहिकासुतः पातु कण्ठं च मे केतुः स्कन्धौ पातु ग्रहाधिपः हस्तौ पातु सुरश्रेष्ठः कुक्षिं पातु महाग्रहः सिंहासनः कटिं पातु मध्यं पातु महाशूरः ऊरू पातु महाशीर्षो जानुनी मेति कोपनः पातु पादौ च मे क्रूरः सर्वाङ्गं नरपिङ्गलः यैदं कवचं दिव्यं सर्वरोगविनाशनं सर्वशत्रुविनाशं च धारणाद्विजयी भवेत्।